सत्संग दीक्षा स्वामीनारायण साक्षात् अक्षर पुरुषोत्तमः सर्वेभ्यो परमं शान्तिम् आनन्दं सुखमर्पयेत्। देहोऽयं साधनमुक्तिर्नो भोगमात्र साधनं दुर्लभो न स्पृशयं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः नैव सः परमं लक्ष्यम् अस्य मनुष्यजन्मनः नाशाय सर्वदोषाणां ब्रह्मस्थितेर्वाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्बनं सर्वोदयं सत्संगात् लभ्यते निश्चितं जनैः अथ सदैव सत्संगः करणीयो मुमुक्षुभिः। चलो सत्संग स्थापितस्तस्मात् दिव्यो परब्रह्मणा स्वामिनारायणेन साक्षात् देवावतीर्य च। सत्संगात् विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्संगदीक्षेति स्वास्यात् विरच्यते। सत्यस्य स्वात्मना संग सत्यस्थ परमात्मना सच्चगुरो संग सत्यास्थानं तथैव च। दीक्षेति दृढ संकल्प शास्त्रदं निश्चयो चलः